सर्वेभ्यो नमस्कारः। पुनः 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 एकवारं स्वागतं व्याहरामि। अस्माकं इदानीं आरम्भं। सप्ताहे सप्ताहे वयम् एतस्मिन् प्रसङ्गे भागं स्वीकृतवन्तः। सम्यक् रूपेण सनातनधर्मस्य विषये अस्माकं गुरुमहोदयः काप्रेवर्येण उक्तं एवं ज्ञानदानं प्राप्तवन्तः। इदानीमपि एवमेव अग्रे गच्छामः। प्रप्रथमं यथा वयं कुर्मः, वन्दे मातरम् इति देशभक्तिगीतं, तदनन्तरं वेदप्रारम्भश्लोकान् अपि पठामः। अद्य अस्माकं मध्ये लक्ष्मी शर्वाणी, चिरञ्जीवी लक्ष्मी शर्वाणी आगतवती। सा मम 10-दिन-सम्भाषणशिबिरे यदा सा अष्टमकक्षायां आसीत्, तस्मिन् समये सा संस्कृतसम्भाषणम् आरम्भं कृतवती। इदानीं सा 11 कक्षायां पठनं करोति। सः वीणावादनमपि करोति। इदानीं तु वन्दे मातरं गीतम् एवं शुक्लाम्बरधरम् इत्यादि श्लोकान् अपि गायति। अस्तु, अहम् आह्वानं व्यवहरामि। शर्वाणी महोदये, निवासं तु काकिनाडपट्टणं खलु महोदय? अन्म्यूट् करोतु महोदय। काकिनाडपट्टणे खलु निवासं? शर्वाणी, अन्म्यूट् करोतु कृपया। आं महोदय। आम्, अस्तु, धन्यवादः। अस्तु, आगच्छन्तु, आरम्भं करोतु। आं श्रीगुरुभ्यो नमः। वन्दे मातरम्, वन्दे मातरम्, सुजलां सुफलां मलयज शीतलां तस्य श्यामलां मातरं वन्दे मातरम्। शुभ्रजोत्स्ना पुलकितयामिनीं, पुल्लकुसुमित द्रुमदलशोभिनीं, सुहासिनीं सुमधुरभाषिणीं, सुतदां वरदां वन्दे मातरम्, वन्दे मातरम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि, विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुरेव गतिः गुरुमेव भजे, गुरुनैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम्, आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं, नमामि भगवत्पादं शङ्करं लोकशङ्करं। शङ्करं शङ्कराचार्यं केशवं बादरायणं, सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने, व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। असतो मा सद्गमय
तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ॐ शान्तिः शान्तिः शान्तिः। मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अस्तु, उत्तमं। धन्यवादः महोदय, उत्तममस्ति। अस्तु, इदानीम् अहं अस्माकं गुरुवर्यं नरेन्द्रकाप्रेवर्यं प्रणामं कृत्वा चरणस्पर्शं कृत्वा आह्वयामि। महोदय आगच्छन्तु, कृपया भवतः ज्ञानदानम् आरम्भं करोतु। हरि ओम्। धर्मे मतिर्भवतु वः सततोत्थितानां सह्येक एव परलोकगतस्य बन्धुः अर्थास्त्रियश्च निपुणैरपि सेव्यमानाः नैवाप्तभावमुपयान्ति न च स्थिरत्वम्। धर्मदृढस्तब्धमूलः वेदस्कन्धः पुराणशाखाढ्यः क्रतुकुसुमः मोक्षफलः मधुसूदनपादपूजयति। सभायै नमः। वेदसंस्कृतिसमितेः एषः उपक्रमः अत्यन्तं गृहणीयः। यत् प्रतिसप्ताहे शनिवासरे आङ्ग्लभाषायां भानुवासरे संस्कृतभाषायां च वेदानां संस्कृतेः विषये चिन्तनम् अभ्यासः भवेत्। तत्र अनेके वक्तारः, अनेके श्रोतारः, अनेके विषयाः प्रतिसप्ताहम् अभ्यस्यन्ते, विचारश्च भवति। तत्र इदानीं भानुवासरे सदाचारस्वरूपम् इति अंशं स्वीकृत्य अस्माकं चिन्तनं जायमानमस्ति। तस्मिन् चिन्तने अद्य वयम् अग्रे गच्छामः। अद्य अस्ति उत्तरायणपर्वकाले वैशाखकृष्ण एकादशी। इयम् अपरा एकादशी इति नाम्ना सुप्रसिद्धा। भगवतः आञ्जनेयस्य सांप्रदायिकः जन्मोत्सवः आन्ध्रदेशीयानां ह्यस्तनदिवसे सम्पन्नः। अद्य वयम् एकादशी व्रताचरणं, तत्र च उपवासः, हरिकीर्तनं, हरिकथा श्रवणम् एतच्च कर्तव्यम्।
विशिष्य इदानीं ग्रीष्मकालः सर्वे जनाः अत्यन्तम् आतपग्रस्ताः तप्ताः श्रान्ताः तृषिताः वयं सर्वे मिलित्वा विश्वपोषकं श्री परमेश्वरं प्रार्थयामः यावत् शीघ्रं वृष्टिः भवतु आतपस्य बाधा न्यूना भवतु जनानाम् आरोग्यं भवतु तथैव पशुपक्ष्यादीनां सर्वेषां जीवनं भवतु। अस्तु एवं प्रास्ताविकम् उक्त्वा इदानीं वयम् अस्माकं विषयं प्रति गच्छामः। तत्र सायंकाले संध्यावन्दनं कर्तव्यं। संध्यावन्दनात् परं ब्रह्मचारिणः अग्निकार्यं कुर्वन्ति। तदनन्तरं गृहस्थाः तदनन्तरं ब्रह्मचारिणः देवता गुरु वृद्धान् नमन्ति। अनन्तरं सायंकालीन भोजनार्थं सिद्धाः भवन्ति। तथैव गृहस्थाः औपासनम् अग्निहोत्रम् अनुष्ठीय देवता गुरुवृद्धान् प्रणम्य अन्यानि कार्याणि पश्यन्ति। एतावान् विषयः पूर्वस्मिन् भानुवासरे अस्माभिः दृष्टः। अद्य वयं सायंकाले अन्यानि कार्याणि कानि कानि भवन्ति, कानि कार्याणि न कर्तव्यानि सायंकाले, तद्विषये पश्यामः। तत्र प्रथमं दीपप्रज्वलनं सायंकाले कर्तव्यं भवति। तत् कथं कदा अस्मिन् विषये महर्षिः मरीचिः एवं बोधयति। रवेरस्तं समारभ्य यावत् सूर्योदयो भवेत् यस्य तिष्ठेत् गृहे दीपः तस्य नास्ति दरिद्रता। नाम सूर्यास्तादारभ्य सूर्योदय पर्यन्तं यदा सूर्यः अस्तं गच्छति तदा दीपस्य प्रज्वालनं कर्तव्यं। स च दीपः आरात्रिः तिष्ठेत् सूर्योदय पर्यन्तं परस्मिन् दिने पूर्वाह्णे। एवं यस्य गृहे आरात्रिः दीपः तिष्ठति, आरात्रिं दीपः तिष्ठति, तस्य गृहे दारिद्र्यं न भवति इति तस्य फलं कथितम्। स च दीपः कुत्र स्थापनीयः तर्हि आयुर्दः प्राङ्मुखो दीपः, धनदस्यात् उदङ्मुखः, प्रत्यङ्मुखः दुःखदः असौ, आनिदो दक्षिणामुखः। एवं प्रकारेण दीपः कुत्र भवेत् तदपि सूचितम्, आदेशितम्। प्राङ्मुखः दीपः आयुष्यं ददाति, उत्तरमुखः दीपः धनं ददाति, प्रत्यङ्मुखः दीपः दुःखं ददाति, दक्षिणदिङ्मुखः दीपः हानिं करोति।
अतः पश्चिममुखः वा दक्षिणमुखः वा दीपः न प्रज्वलनीयः अपितु प्राङ्मुखः दीपः भवेत् उत्तरमुखः दीपः भवेत् येन आयुषः धनस्य च वृद्धिः भविष्यति। तदनन्तरं किं कर्तव्यं दीपप्रज्वालनानन्तरं तर्हि ब्रह्मपुराणे एवम् अस्ति। देवार्चनं प्रकर्तव्यं त्रिकालेऽपि यथा क्रमम् अशक्तौ विस्तरात् प्रातः मध्याह्ने गन्धमादितः सायं नीराजनं कुर्यात् त्रिकालं तुलसीदलं यथा संध्या तथा पूजा त्रिकाले मोक्षदा स्मृता। त्रिषु कालेषु नाम प्रातः मध्याह्ने सायं एवं त्रिषु कालेषु देवार्चनं कर्तव्यं देवतानां पूजनं कर्तव्यम्। यस्य शक्तिः नास्ति तस्य कृते कश्चन तत्र लघुमार्गः अपि दर्शितः। षोडशोपचारैः विस्तृता पूजा प्रातःकाले भवेत्। मध्याह्नकाले केवलं गन्धपुष्पधूपदीपनैवेद्यादि पंचोपचार पूजा मध्याह्ने भवेत्। सायंकाले केवलं नीराजनं कृत्वा तुलसी समर्पणं भवेत्। तत्र तुलसीदल समर्पणं तु त्रिषु कालेषु विहितमस्ति। यथा त्रिकाल संध्यानुष्ठानम् अत्यन्तम् अवश्यं कर्तव्यं तथैव त्रिकालं देवता पूजनम् अत्यन्तं प्रशस्तम्। तेन मोक्षः लभते। एवं सायंकाले दीपप्रज्वलनानन्तरं देवतानां पूजनं कर्तव्यम्। धर्मः सदाचारः। देवपूजनानन्तरं वैश्वदेवं कुर्यात्। विष्णुपुराणे एवं कथितं पुनः पाकमुपादाय सायम् अपि अवनीपते वैश्वदेवनिमित्तं तु पत्न्या सार्धं बलिं हरेत् अतिथिं चागतं तत्र स्वशक्त्या पूजयेत् बुधः। सायंकाले पुनः पाकं कृत्वा वैश्वदेवार्थम् अन्नं स्वीकृत्य देवयज्ञः भूतयज्ञः मनुष्ययज्ञः एते त्रयः यज्ञाः पुनः सायंकाले भवेयुः। ततश्च आगतः अतिथिः अवश्यं पूजनीयः। एवं प्रकारेण सायंकालीनः विधिः अत्र प्रतिपादितः। वैश्वदेवः कथं कर्तव्यः, वैश्वदेवस्य स्वरूपम् इत्यादि विषयः अस्माभिः माध्याह्नकाले दिवसस्य चतुर्थे भागे किं किं कर्तव्यं पंचमे भागे विहितकर्मणां चिन्तनावसरे चिन्तितमस्ति। अतः इदानीं सः विषयः अधिकः न भवति। ततश्च भोजनम् एतत् द्वितीयभोजनं भवति। अस्य विषये द्वितीयभोजनस्य विषये महर्षिः याज्ञवल्क्यः एवं वदति। उपास्य पश्चिमां संध्यां हुत्वाग्नीन् समुपास्य च भृत्यैः परिवृतो भुक्त्वा नातितृप्तः अथ संविशेत्।
अस्य तात्पर्यमेवमस्ति आदौ सायं सन्ध्यां कृत्वा अनन्तरं देवता गुरु वृद्ध अग्नीन् प्रणम्य औपासनादिकं कृत्वा भृत्यैः सह सेवकैः सह मित्रैः सह नातितृप्तः भुक्त्वा अत्यन्तं तृप्तिकरं भोजनं न कर्तव्यम् अपि तु सायंकाले लघुभोजनं कृत्वा अथ संविशेत् तदनन्तरं शयनोपक्रमः भवेत् इति। अत्र विज्ञानेश्वरः व्याख्याकारः एवं वदति भोजनात् परम् आयव्ययादि गृहचिन्तां निर्वर्त्य अद्यतनः अर्थव्यवहारः कियान् अस्ति आयः कियान् अभवद् व्ययः अद्य कियद्धनम् आगतं कियद्धनं व्ययीकृतं तत्सर्वमपि सायंकालीनभोजनानन्तरं सम्यक् विचिन्त्य लिखित्वा तस्य गणनादिकं सम्यक् सम्पाद्य तत्सर्वं संरक्ष्य अनन्तरं शयनोपक्रमः कर्तव्यः। इदानीं सायंकाले किं न कर्तव्यं तद्विषये यमस्य वचनं दर्शयन्ति। चत्वारि इमानि कार्याणि सन्ध्यायां परिवर्जयेत् आहारं मैथुनं निद्रां स्वाध्यायं च चतुर्थकम्। तत्र विशिष्य सायंकाले इमानि चत्वारि कार्याणि न कर्तव्यानि तानि कानि इत्युक्तौ आहारसेवनं न भवेत्, मैथुनं नाम स्त्रीसङ्गः न भवेत्, निद्रा न भवेत्, स्वाध्यायः अपि न भवेत्। एतत् सर्वं सायंकाले निषिद्धम्। तर्हि भोजनं कथितं खलु तन्नाम रात्रिभोजनं। तत्र सायंकालस्य रात्रेश्च विभागः कर्तव्यः। सायंकाले केवलं सन्ध्यावन्दनं देवतार्चनं होमः एमानि कार्याणि साधनीयानि। तर्हि सायंकालः नाम कः? तर्हि कथयन्ति सायं सन्ध्या त्रिघटिका अस्तादुपरिभास्वतः सूर्यस्य अस्तादारभ्य घटिकात्रयः कालः। घटिकात्रयः इत्युक्तौ 12 निमेषाधिक 1 घण्टा कालः। तावत्पर्यन्तं भोजनस्य तथा च स्वाध्यायस्य एवं निद्रायाः मैथुनस्य च निषेधः। तर्हि सायंकालसमाप्त्यनन्तरं भवति रात्रिकालः। प्रदोषः इति वा वदन्ति। रात्रेः प्रथमः यामः। तस्य अवधिः कः तद्विषये तत्र कर्तव्यविषये शौनकस्य वचनमेवमस्ति। निशायाः प्रथमे यामे जपयज्ञार्चनादिकं स्वाध्यायः भोजनं प्रोक्तं वर्जयित्वा महानिशाम्।
रात्रेः यः प्रथमः यामः तत्र जपः यज्ञः अर्चनं स्वाध्यायः भोजनम् एतत् सर्वं कर्तुं शक्यते कर्तव्यं किञ्च महानिशायाम् इमानि कार्याणि न भवन्ति। तर्हि महानिशा नाम किं तद्विषये व्यासस्य वचनं महानिशा तु विज्ञेया मध्यं यामद्वयं निशि। रात्रेः चत्वारः भागाः कृत्वा तत्र द्वितीयः तृतीयः एवं मध्यवर्तिनौ द्वौ भागौ नाम तावान् कालः महानिशा इति कथ्यते। यतोहि रात्रेः अन्तिमः भागः ब्राह्ममुहूर्तः तदा पुनः जागरणप्रभृति कार्याणि भवन्ति। रात्रेः प्रथमे यामे जपयज्ञार्चनादिकं स्वाध्यायः भोजनम् इमानि कार्याणि भवन्ति। सार्धप्रहरयामान्तः इति छन्दोगपरिशिष्टात् सार्धप्रहरानुज्ञा आपद्विषयेति आचारसारः। यामान्तः नाम सार्धप्रहरः इति सामवेदिनां परिशिष्टे यत् प्रतिपादितं तत्तु आपत्कालविषयः इति आचारसारस्य अभिप्रायः। अस्तु, आयुर्वेदे एवं कथितमस्ति घटिका दशकात् अर्वाक् निशिभुञ्जीत नित्यशः। रात्रिः 30 घटिकात्मकः कालः। दिवसस्य 30 घटिकाः, रात्रेः 30 घटिकाः। तत्र 10 घटिका कालः। तत्पूर्वमेव भोजनं कर्तव्यम्। तदूर्ध्वं रात्रौ भोजनं निषिद्धम्। नाम अतिविलम्बेन इत्युक्तौ 10वादनपर्यन्तम्, ततः परं रात्रिभोजनं न कर्तव्यम्। तत्पूर्वमेव रात्रिभोजनं समापनीयम्। यावत् शीघ्रं रात्रिभोजनं समाप्यते तावत् उत्तममेव। अग्रे रात्रिभोजनस्य विषये केचन विशेषाः वैद्यशास्त्रे ये सन्ति तान् वयम् अत्र पश्यामः। एवमत्र उक्तमस्ति अस्तङ्गतेर्के तेजस्तु तमसाच्छाद्यते भृशं कोष्ठाग्निर्वर्धते तस्मात् रात्रौ भुक्तं प्रजीर्यति विदाहीन्यन्नपानानि दिवा भुङ्क्ते मानवः तद्विदाः प्रशान्त्यर्थं रात्रौ क्षीरं प्रशस्यते। यदा सूर्यः अस्तं गच्छति शनैः शनैः प्रकाशः गच्छति, अंधकारः सर्वत्र भवति, अंधकारेण आच्छादितं भवति सर्वं। तस्मिन् समये कोष्ठाग्निः वर्धते। यः अन्नकोशः इति जठरे भवति, उदरभागे भवति, सः अग्निः प्रवृद्धो भवति। अतः तस्मिन् समये यद् भोजनं क्रियते तज्जीर्णं भवति। तत्र
दिवसकाले विदाहि पदार्थानां भोजनं सेवनं पानं मनुष्याः कुर्वन्ति। तेन शरीरस्य दाहः भवति। तस्य दाहस्य निवृत्तये रात्रौ क्षीरभोजनं प्रशस्तम्। क्षीरं नाम पयः, दुग्धं। रात्रौ क्षीरेण सह भोजनं भवेत्। रात्रौ क्षीरभोजनविषये अन्यानि अपि वचनानि सन्ति। यथा रात्रौ क्षीरं न भुञ्जीत, यदि भुञ्जीत न स्वपेत्, सुप्तस्य च्यवते वीर्यं, दिवा क्षीरं हितं ततः इति केचन शंसन्ति देहप्रकृतिमात्मनाम्। विशिष्य ब्रह्मचारिणां कृते, सन्यासिनां कृते, वानप्रस्थानां कृते रात्रौ क्षीरभोजनं प्रशस्तं नास्ति। येन तेषां वीर्यहानिः भवति। अतः रात्रि भोजन समये अथवा रात्रौ शयनात् पूर्वं क्षीरपानं तेषां कृते निषिद्धमस्ति। ततश्च यस्य यादृशी प्रकृतिः तस्य तादृशः आहारः वैद्यानां मार्गदर्शनानुसारेण भवेत्। प्रादोषिकं दिवा क्षीरं, दिवसे क्षीरं प्रादोषिकं भवेत्, रात्रौ क्षीरं तद् औषसम्, औषसं क्षीरं रात्रौ भवेत्। एवं केचन क्षीर भोजनस्य विषये उपदेशं कुर्वन्ति। अस्तु, तद्विषये प्रत्येकः अपि स्वस्य शरीरतत्त्वं सम्यक् विज्ञाय वैद्यानां मार्गदर्शनानुसारेण तेषां कथनानुसारेण आहारस्य सेवनं कर्तव्यम्। रात्रिभोजने किं न भवेत् तद्विषये आयुर्वेदे एवम् अस्ति। शुण्ठी दधि क्षौद्रतिलं च तैलं सर्वाणि शाकानि च तिक्तवन्ति, रात्रौ न भुञ्जीत विदाहि चान्नम्, आयुः क्षयं क्षीणबलं करोति। शुण्ठी रात्रिभोजनेन भवेत्, दधि रात्रिभोजनेन भवेत्, तिलाः तैलं तथा च तिक्तपदार्थाः तिक्तशाकाः रात्रिभोजने न भवेयुः। तथा हि विदाहि अन्नं रात्रौ न भवेत्। तेन आयुषः क्षयः भवति, बलस्यापि क्षयः भवति। एवं प्रकारेण रात्रिभोजने निषिद्धानां कथनं कृतम्। इदानीम् अग्रे शौनकस्य वचनमस्ति। रात्रिभोजनं कदा कदा न कर्तव्यं, केषु दिवसेषु रात्रिभोजनं न कर्तव्यं तद्वदन्। आदित्ये पर्वसंक्रान्तौ, व्यतीपाते पितुर्दिने, अभ्यङ्गञ्चोपवासञ्च न कुर्यान्निशि भोजनम्।
अष्टम्यां चतुर्दश्यां भानुवासरे श्राद्धदिवसे तत्पूर्वदिवसे एकादश्यां दशम्यां द्वादश्याम् अमायां संक्रांतिदिवसे पूर्णिमायां व्यतिपातयोगदिवसे एतेषु दिवसेषु रात्रौ भोजनं न कर्तव्यम्। एतेषु दिवसेषु उपवासः कर्तव्यः। अभ्यङ्गम् अपि न कर्तव्यम्। एवम् रात्रिभोजनं कदा न कर्तव्यं तत् प्रतिपाद्य एतान् दिवसान् विहाय अन्येषु दिवसेषु लघुभोजनम् अमात्यैः सह रात्रौ भवितुमर्हति। तथा च प्रयोगपारिजाते इतोपि विशेषः पुण्यतीर्थे पुण्यकाले निमित्ते च तथा सति एकभक्तं प्रकुर्वीत स्नानं शीतेन वारिणा। यदा वयं पुण्यतीर्थं गच्छामः नाम महानदी समीपं गच्छामः देवता दर्शनार्थं श्राद्धादिकर्म कर्तुं नदी स्नानार्थं यदा गच्छामः तदा तस्मिन् महाक्षेत्रे पुण्यतीर्थे तथैव पुण्यकाले नाम यथा ग्रहणपर्व भवति संक्रांतिः भवति अमा भवति एते पुण्यकालः। एवं यदा निमित्तं भवति एवं च अन्यानि अपि निमित्तानि यज्ञदीक्षा भवति देवतानां प्रतिष्ठादि उत्सवाः भवन्ति। एतेषु निमित्तेषु अपि रात्रौ भोजनं न कर्तव्यम् इति रात्रिभोजनस्य निषेधः। पुनः स्नानं शीतेन वारिणा एतेषु सन्दर्भेषु शीतजलेन स्नानं कर्तव्यम् एवमपि विशेषः। भोजनविधिस्तु पूर्वम् उक्तः एव। रात्रिभोजने कश्चन विशेषः आह्निकचन्द्रिकायाम् उक्तः। रात्रिभोजने पात्रस्य अधः मण्डनं न कर्तव्यम्। एवं प्रकारेण केचन विशेषाः आचाराः विज्ञाय रात्रिभोजनं कर्तव्यम्। रात्रिभोजनानन्तरं शयनात् पूर्वं किं कर्तव्यम् तद्विषये दक्षस्य वचनम् एवमस्ति। प्रदोष पश्चिमौ यामौ वेदाभ्यासेन वै नयेत् यामद्वयं शयानस्तु ब्रह्मभूयाय कल्पते। रात्रेः द्वौ यामौ यामद्वयकालः वेदाभ्यासार्थं भवेत्। तस्मिन् समये अवश्यं वेदानाम् अभ्यासः कर्तव्यः। रात्रिभोजनात् परं शयनात् पूर्वं वेदाभ्यासः कर्तव्यः। यामद्वयं निद्रा कर्तव्या, ततोपि अधिका निद्रा न कर्तव्या। एवं प्रकारेण यः करोति सः ब्रह्मभूयाय कल्पते। एवं तस्य प्राशस्त्यमपि कथ्यते।
अत्र वेदपदेन वेदग्रहणम् अंगोपांगयोः उपलक्षणम्। वेदशब्देन वेदानाम् अंगानि वेदानाम् उपांगानि च अपि बोधितानि भवन्ति। अतः वेदाभ्यासस्य भागत्वेन वेदस्य अंगानाम् अभ्यासः वेदस्य उपांगानाम् अभ्यासः अपि कर्तव्यः। एतदेव चतुर्विंशतिमते ग्रन्थे प्रतिपादितमस्ति। तत्र एवं बोधितमस्ति वेद वेदांत वेदांग मीमांसा न्याय दर्शनम् इतिहास पुराणञ्च धर्मशास्त्राणि च अभ्यसेत्। एताः विद्याः रात्रौ अभ्यसनीयाः भवन्ति। वेदानाम् अभ्यासः वेदान्तस्य अभ्यासः वेदस्य अंगानाम् अभ्यासः। वेदस्य अंगानि नाम शिक्षाशास्त्रं ज्योतिषशास्त्रं छन्दशास्त्रं निरुक्तशास्त्रं व्याकरणशास्त्रं कल्पशास्त्रं च। इमानि षट् वेदस्य अंगानि भवन्ति। तथैव मीमांसा शास्त्रस्य अभ्यासः न्यायदर्शनस्य अभ्यासः इतिहासस्य अभ्यासः पुराणानाम् अभ्यासः एवं धर्मशास्त्राणाम् अभ्यासः अपि रात्रौ कर्तव्यः। एवं प्रकारेण सायं संध्यावन्दन प्रभृति शयन पर्यन्तं केन क्रमेण कानि कानि कार्याणि विहितानि कानि निषिद्धानि भोजन विषये के पदार्थाः ग्राह्याः के पदार्थाः न ग्राह्याः एतत् सर्वम् अस्माभिः यथाशास्त्रं दृष्टम्। इदानीं शयनविधिः कथं शयनं कर्तव्यं तद्विषये विचारः भवति। स्मृतिचन्द्रिकायां तत्र एवं वचनमस्ति कृतपादादिशौचश्च भुक्त्वा सायं ततो गृही गच्छेत् अस्फुटितां शय्यां ततो दारुमयीं नृप। हस्तमुखपादप्रक्षालनादिकं कृत्वा भोजनानन्तरं गृहस्थः सर्वाणि कार्याणि निर्वर्त्य समाप्य वेदाभ्यासान्ते काष्ठनिर्मितां शय्यां कृत्वा तत्र शयनं कुर्यात्। तत्र विष्णुपुराणे एवमस्ति गच्छेत् शय्याम् अस्फुटिताम् एकदारुमयीं नृप नाविशालां न वैभुनां नासमां मलिनां तथा न च दन्तमयीं शय्याम् अधितिष्ठेत् अनास्त्रिताम्। यत्र शयनं कर्तव्यं सा नाम शय्या। शय्या कीदृशी भवेत् तद्विषये विष्णुपुराणे एवमस्ति अस्फुटिताम्। शय्या स्फुटिता त्रुटिता भग्ना न भवेत् अपितु निर्दुष्टा उत्तमा भवेत्। तथा च सा शय्या एकविधेन काष्ठेन निर्मिता भवेत्। शय्या निर्माण समये
कानिचन एकस्य वृक्षस्य काष्ठानि कानिचन अन्यस्य वृक्षस्य काष्ठानि एवं भिन्न भिन्न वृक्षकाष्ठ निर्मित शय्या न कर्तव्या एकविधेन काष्ठेन निर्मिता शय्या भवेत् सा शय्या अति विशाला न भवेत् अति लघ्वी अपि न भवेत् तथा च असमा शय्या न भवेत् अपितु समा भवेत् मलिना शय्या न भवेत् दंतादि निर्मिता शय्या अपि न भवेत् तथा च अवश्यं शय्यायाः उपरि आस्तरणं भवेत् अनास्तृतां शय्यां न शयीत शय्यायाः उपरि अवश्यम् आस्तरणं भवेत् अत्र अन्यदपि वचनं वराहमिहिरस्य एवमस्ति शय्या निर्माणे एकद्रुमेण धन्यं वृक्षद्वय निर्मितं च धन्यतरं त्रिभिरात्मज वृद्धिकरं चतुर्भिरथो यशश्चाग्र्यं पञ्चवनस्पतिरचितं पञ्चत्वं याति तत्र यश्येते षट्सप्ताष्टतरूणां काष्ठैर्घटितं कुलं हन्ति एवं प्रकारेण अत्र वराहमिहिरस्य वचने शय्यानिर्माणं कीदृशं भवेत् तत् सूचितमस्ति एकद्रुमेण धन्यम् एकवृक्षनिर्मितशय्या धन्यं करोति वृक्षद्वयनिर्मितं च धन्यतरं त्रिभिः आत्मजवृद्धिकरं त्रिभिर्वृक्षैः निर्मिता शय्या पुत्रपौत्रादीनां वृद्धिं करोति चतुर्भिः अथ यशः चतुर्भिः वृक्षैः निर्मिता शय्या यशः प्रदायिनी भवति एतावत्पर्यन्तमेव योग्यं भवति ततः परं योग्यं न भवति पंचवनस्पतिरचितं पंचत्वं याति तत्र यश्येते पंचवनस्पतिरचिता शय्या चेत् तत्र मरणभीतिः भवति षट् सप्त अष्ट वृक्षैः निर्मिता शय्या चेत् कुलक्षयः भवति एवं तत्र विशेषः अस्मिन् विषये शङ्खस्य वचनम् एवमस्ति न शीर्णायां खट्वायां नान्यवर्णोपसेविताम् अनभ्युक्ष्येति दन्तमयीं मृतहस्तिदन्तमयीम् इत्यर्थः अन्ये जनाः यत्र शयनं कुर्वन्ति तत्र शयनं न कुर्वन् न विना तस्याः प्रक्षालनं तत्र पुनः शयनं न गच्छति यदि अन्ये जनाः तत्र शयनं कुर्वन्ति तर्हि सा शय्या अस्माभिः आदौ सम्यक्तया प्रक्षाल्य अनन्तरमेव तत्र शयनं कर्तव्यम् दन्तमयी शय्या इत्यस्य अर्थः मृतहस्तिदन्तमयी यः गजः मृतो भवति तस्य दन्ताः निष्कास्य तैः दन्तैः केचन शय्याम् इच्छन्ति कुर्वन्ति तस्याः निषेधः अस्ति अग्रे पुनः वदन्ति मृतदन्तमये विद्युद्दग्धे दर्भपलाशजे न शयीत नरो धान्ये शयने पंचदारुजे
दग्धशय्या न भवेत्, शय्या दग्धा अपि न भवेत्, दर्भनिर्मिता पलाशनिर्मिता अपि शय्या न भवेत्, धान्यस्य उपरि शयनं न कुर्यात्, तथा च पंचविध वृक्षैः निर्मिता शय्या अपि न भवेत्। येषां निषेधः अस्ति पंचवृक्षाणां तेषां नामानि अत्र अग्रे पारिजाते कथिताः। उदुम्बर वट अश्वत्थ च्यूत जम्बुद्रुमांस्तथा अश्मपीठोत्थितांश्चैव घटसिक्ततरूंस्त्यजेत्, करिभग्नकृते चैव न शयीत क्वचिन्नरः। नाम ये यज्ञियाः वृक्षाः पंचपल्लवाः इति वदामः कलशे स्थापनार्थं। तत्र उदुम्बरः एकः, वटः द्वितीयः, अश्वत्थः तृतीयः, आम्रवृक्षः चतुर्थः, जम्बुवृक्षः जम्बूफलस्य वृक्षः पञ्चमः। एते पञ्चवृक्षाः शय्यानिर्माणार्थं त्याज्याः। तथा च ये वृक्षाः अस्माभिः घटेन जलसेचनद्वारा पोषिताः संवर्धिताः, तेषां वृक्षाणां काष्ठैः निर्मिता शय्या न भवेत्। तथैव पाषाण यत्र पाषाणः भवति तादृशी शय्या अपि न भवेत्। एवं शय्या निर्माण समये काष्ठानां विधिनिषेधाः प्रतिपादिताः। इदानीं शय्यायाः प्रमाणं नाम मानं कीदृशम् इति तद्विषये शिल्पशास्त्रस्य विचारः अस्ति। 84 पर्वाणि दैर्घ्येन परिकल्पयेत्, 6 अंगुलानि विस्तारं मञ्चकं हस्तसंमितम्। एकहस्त उन्नतः भवेत् मञ्चः, तस्य दीर्घता भवेत् 84 पर्वाणि, विस्तारः भवेत् 6 अंगुलात्मकः। एवं शय्यायाः प्रमाणमपि शिल्पशास्त्रे कथितमस्ति। एवं शय्या विधातव्या सर्वेषां शयनोचिता, मानाधिक्ये दरिद्र स्यात्, मानहीने सुखक्षयः। एवं प्रकारेण शयनयोग्या शय्या कल्पनीया निर्मातव्या। तत्र यदि मानम् अधिकं भवति तर्हि दरिद्रता आगच्छति, यदि मानं न्यूनं भवति तर्हि सुखं नश्यति। एवं प्रकारेण शय्यायाः नाम मञ्चस्य नाम पर्यङ्कस्य निर्माणं सूच्यते। अत्रैव आयामः सप्तताल स्यात्, चतुस्तालं च विस्तृतं, द्वितालम् उन्नतमज्ञेयम् एतत् पर्यङ्कलक्षणम्। तत्रैव विशेषः पर्यङ्कः। पर्यङ्कः नाम राज्ञः राज्ञां गृहेषु शयनार्थं यः मञ्चः भवति अत्यन्तं श्रेष्ठः उत्तमः भवति, तस्य पर्यङ्कः इति संज्ञा। तस्य प्रमाणमपि अत्र कथ्यते। आयामः सप्तताल स्यात्, चतुस्तालं च विस्तृतं, द्वितालम् उन्नतमज्ञेयम् एतत् पर्यङ्कलक्षणम्। सामान्यशय्यायाः अपेक्षया पर्यङ्कः उन्नतः अपि भवेत्, विस्तृतः अपि भवेत्, दीर्घः अपि भवेत्। बौधायनः एवं वदति अग्रे।
आत्मशय्या आसनं वस्त्रं जाया अपत्यं कमण्डलुः शुचीनि आत्मनः एतानि परेषाम् अशुचीनि च। शय्या स्वस्य एव भवेत्, अन्यस्य शय्या अस्माभिः न स्वीकर्तव्या। तत्र अनुज्ञा भवेत्। पुनश्च यदि अन्यस्य शय्यायां शयनं कर्तव्यं तर्हि तत्र तस्य अनुज्ञा भवेत्। पुनः तस्य शुचिता अपि साधनीया। याज्ञवल्क्यस्य वचनं तत्र दर्शयन्ति, परशय्या आसन उद्यान गृहयानानि वर्जयेत्, अदत्तानि अग्निहीनस्य नान्नम् अद्यात् अनापदि। परशय्या, पर आसनं, पर उद्यानं, परगृहं, परयानम् एतत् सर्वम् अदत्तं चेत् वर्जनीयम्। एवं केचन विशेषाः सन्ति। तदनन्तरं शयनात् पूर्वं किं किं तत्र करणीयं, किं किं तत्र स्थापनीयम्, अयं विषयः अग्रे प्रतिपादितः अस्ति। तस्य अग्रे प्रतिपादितस्य अंशस्य चिन्तनं वयम् आगामिनि भानुवासरे कुर्मः। अद्य एतावता अत्र समापयामः। अस्तु। सदाचार स्वरूपम् इति विषयं स्वीकृत्य अस्माभिः प्रायः 8 मासाः व्यतीताः। भानुवासरेषु वयं ग्रन्थाधारेण शास्त्रवचनाधारेण अस्य विषयस्य अभ्यासं चिन्तनं कुर्वन्तः स्मः, कृतवन्तः। प्रायः आगामिनि भानुवासरे अथवा तदनन्तरं भानुवासरे अस्य सदाचारस्वरूपस्य समापनं वयं कुर्मः। अहं मन्ये प्रायः इतः परं द्वितीय भानुवासरे वयं अस्य समापनं कुर्मः। तदनन्तरं नूतनस्य अंशस्य अग्रे कथम् इति विषये सर्वैः सह विचिन्त्य, यथा वेदसंस्कृतिसमितेः ज्येष्ठाः अध्यक्षाः अन्ये च पदाधिकारिणः यथा आदिशन्ति, यथा चिन्तयन्ति, तथा अग्रे भविष्यति। प्रायः इतः परं सप्ताहद्वयं नाम भानुवासरद्वयं सदाचारस्वरूपं चलति। एतावत् इदानीं निवेद्य अग्रे किं सर्वे इच्छन्ति, सर्वेषां मनसि किं किं पठितुं मनः अस्ति, तथा च कस्य ग्रन्थस्य अभ्यासः अथवा संस्कृतस्य अभ्यासः कथं भवेत् इति विषये अपि कृपया स्वस्व अभिप्रायान् सर्वे वदेयुः। तथैव संस्कृताभ्यासम् अपि अवश्यं कुर्युः। प्रत्येकः अपि जनः, प्रत्येकः अपि श्रोता अवश्यं संस्कृतस्य अभ्यासं कुर्यात्। संस्कृतं सुलभं, संस्कृतं सरलं, संस्कृतं मधुरम् इति सर्वे मनसि कृत्वा अवश्यं संस्कृताभ्यासं कुर्युः इति सर्वेभ्यः निवेद्य
धन्यवादान् प्रणामान् च वितीर्य अहं विरमामि। ओम तत्सत्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। जयतु भारतं, जयतु संस्कृतम्। अस्तु, धन्यवादः। सर्वेषां पक्षतः अहं धन्यवादान् व्यवहरामि महोदय। अनन्तरं आकेळ् प्रभाकर राव महोदय। नमस्कारः सर्वेभ्यः। गुरुजी उक्तवन्तः इदानीन्तन द्वे भानुवासरे पर्यन्तम् अर्थात् जून मासे 7 दिनाङ्के और 14 दिनाङ्कपर्यन्तं सदाचार स्वरूपं विषये प्रवचनानि भविष्यन्ति। तदनन्तरं किं कुर्मः, किं पठामः, सूचना ददातु इति सर्वेभ्यः प्रार्थनां व्याहरामि। So Andaru, please tell your opinion. What shall we take up next lesson? దీని తర్వాత ఏం చదువుదాం? What shall we take up? సంస్కృత భాష గురించి చదువుదామా, లేకపోతే ఏదైనా కథ గురించి చదువుదామా, సాంప్రదాయ విషయాలు దేని గురించి చదువుదాం? మీ ఉద్దేశంలో ఏముంది? ఎవరైనా చెప్పగలరా? ఇప్పుడు చెప్పినా సరే, తర్వాత నాకు మెసేజ్ పెట్టినా సరే. ఆ నెంబర్ అందరికీ తెలుసు అనుకుంటాను. అది వచ్చే వారం చెప్పినా సరే. समूहे अपि प्रेषयितुं शक्नुवन्ति। సమూహంలో కూడా పెట్టొచ్చు. समूहे अपि स्थापयितुं शक्नोति। अत्र BRC मूर्ति महोदय वक्तुम् इच्छन्ति। महोदय वदन्ति कृपया। अन्म्यूट् करोतु महोदय प्रप्रथमम्। महोदय अन्म्यूट् करोतु। ఇప్పుడు ఎలాగూ చెప్తున్నారు కాబట్టి వేదమే చెప్పగలిగితే ఇంకా బాగుంటుంది. వేద అర్థము ఇలా చెప్తూ పోతే బాగుంటుందేమో అని నాకు అనిపిస్తుంది. ఇక వేదం చదవాలి అంటే మనం చాలా దూరంలో ఉన్నామండి. కనీసం అర్థం చెప్పుకుంటూ పోతే కొంత అర్థం అవుతుంది మనుషులకి. అది ఎట్లా అంటే ఆకాశాన్ని అందుకునే ప్రయత్నం చేసినట్టే. మనకి ఇంకా కోతిలా గురుజీని మాట్లాడు. गुरुजी भवान भवतः अभिप्रायं वदतु महोदय। हरि ओम्। श्रुतं। तत्र पश्यामः, यदि सर्वे चिन्तयन्ति तर्हि तत्रापि कश्चन प्रयत्नः भवितुमर्हति। वेदस्य केचन अंशाः ये अस्माकं आवश्यकाः सुलभाः, ततः आरम्भं कुर्मः यदि सर्वे चिन्तयन्ति अवश्यम्। అలాగే కొన్ని రాత్రిపూట భోజనం చేయకూడదు అట్లా అన్నారు కదా, అది ఎట్లా దానికి అంటే అనారోగ్యం వల్ల వాటి వల్ల చేయలేరు కదా, అది దానికి ఎట్లా చేయాలి? అలాగే ఐదు వృక్షాల్లో మనం పడుకోకూడదు. ఈ రోజుల్లో ఏమి చేస్తున్నారో తెలియదు, రెడీమేడ్ థాట్స్. అయితే దీనికి ఏమైనా ప్రత్యామ్నాయం ఏమైనా ఉందా? దానికి ప్రత్యామ్నాయం అని ఏం చెప్పాలి? भोजन विषये तु वयं स्वतन्त्राः।
अस्माभिः प्रयत्नपूर्वकं तत्र विधिनिषेधानां पालनं कर्तव्यम्। शयनविषये अस्माकं यथा भवान् उक्तवान् सर्वं रेडिमेड् भवति, तत्र अस्माकं स्वातन्त्र्यं नास्ति, सत्यम्। अतः तद्विषये तु यत् प्रशस्तं तत् कर्तव्यं, तत्र दोषः न भवति। प्रयत्नपूर्वकं शास्त्रविरुद्धं न कर्तव्यम्। गुरुजी नमस्ते। नमस्ते नमस्ते, वदतु। एतानि नियमानि भवान् उक्तवान्। तानि नियमानि नियमाः तान् नियमाः ते वेदाभ्यासं कृत्वा ब्रह्मस्वरूपं ज्ञात्वा तत्र साधना कर्तुं जनाः एव सर्वेभ्यः वर्तते, सर्वेभ्यः इति। सत्यं सत्यं। सामान्यजनस्य कृते, यदा क्षत्रियजनस्य कृते या उद्योगजनस्य कृते अद्यजन के कार्याणि कुर्वन्ति जनाः, तासां कृते के नियमाः वयं किञ्चित् परिवर्तनं कर्तुं शक्नुमः इति विषये किञ्चित् सूचना। आहारविषयास्तु सर्वेषां समानाः। केवलं वैदिकानाम् अथवा आध्यात्मिकजनानाम् इति मा चिन्तयतु, सर्वेषां कृते समानः। विद्यानां विषये क्षत्रियाः भवन्ति चेत् तेषां कृते राजविद्या नाम नीतिशास्त्रं तथा च अर्थशास्त्रं तथैव दण्डस्य विचारः, इतिहासः, पुराणम्, एताः विद्याः तेषां भवति। ये वैज्ञानिकाः तेषां कृते विज्ञानसम्बद्धाः विषयाः अभ्यसनीयाः। ये उद्योगिनः तेषां कृते इतिहासस्य, पुराणानां, धर्मशास्त्रस्य अभ्यासः, धर्मशास्त्रस्य, इतिहासस्य, पुराणस्य अभ्यासः प्रत्येकेन मनुष्येण कर्तव्यः, न तु ब्राह्मणेन। सः यः कोऽपि वा भवेत्, दलितः वा भवेत्, वनवासी वा भवेत्, म्लेच्छः वा भवेत्, अन्त्यजः वा भवेत्, चाण्डालो वा भवेत्, यः कोऽपि वा प्रत्येकस्य कृते इतिहासस्य, पुराणस्य, धर्मशास्त्रस्य च अभ्यासः आवश्यकः। येषां शक्तिः ते स्वयम् अभ्यस्यन्ति, येषां स्वयं शक्तिः न भवति ते श्रवणं कुर्वन्ति। श्रवणद्वारा किञ्च धर्मशास्त्रस्य, इतिहासस्य, पुराणस्य पठनं, श्रवणं, भगवन्नाम कीर्तनं, भगवतः नाम मंत्रस्य जपः सर्वेषां कृते अस्ति। सामान्याः धर्माः एव प्रायः मया कथ्यन्ते। अहं ब्राह्मणानां धर्मान् अत्र न वदामि। कुत्रचित् क्वचित् ब्राह्मणधर्माः मया प्रतिपादिताः, किञ्च सामान्यतः सर्वत्र ये धर्माः सर्वेषां कृते समानाः तान् एव अत्र वयं चिन्तितवन्तः। इदानीं लोपो जातः, आचरणे नास्ति, सर्वे विस्मृतवन्तः, त्यक्तवन्तः। इति कारणेन एतत् सर्वं नूतनं इति भाति। एतत् अस्मदीयं नास्ति इति भाति।
किंच वस्तुतः मनुष्यमात्रस्य एते धर्माः इति चिन्तनीयम्। अस्तु, अग्रे भवान् संस्कृतं पाठयतु, अन्य विषयान् चिन्तयतु, अहमिदानीं विरमामि। मनुचरित्र पठति चेत् किञ्चित् अधिकं एतत् व्यत्यासरूपे ज्ञातुं शक्नुमः वा? ओम ओम ओम, अवश्यम् अवश्यम्। यदा वयं मनुचरित्र पठामः ओम ओम, तत्र नियमानि बहवः वर्णरीत्या उक्तवन्तः खलु। सत्यं सत्यं, तत्र बहवः नियमाः सन्ति। यदा तत्र मनुस्मृति वा या पराशरस्मृति वा किमपि ओम ओम, स्मृतिनीत्या पठामः सत्यं चेत् तत् सम्यक् अवगाहना भविष्यति। ओम कः वर्णः कथं प्रवर्तनीयम् ओम ओम, इति अपि सत्यं अवगाहना भविष्यति। सत्यं सत्यं। तत्र अद्यतन जनाः कत्र किमपि किं वर्तते, किम् आवश्यकम् इति अपि संयोजनं कृत्वा वक्तुं शक्नुमः। ओम ओम ओम, पूर्वकाले तदेव कथम् सर्वेषां आसीत्, इदानीन्तन राजा कथम् आसीत्, पूर्वतने ब्राह्मणः कथम् आसीत्, इदानीं ब्राह्मणः कथम् आसीत्, सत्यं व्यत्यासं सत्यं सत्यं। दृष्ट्वा व्यत्यासं विश्लेषणं कृत्वा वयं पठितुं शक्नुमः वा? ओम ओम, सो तद् एका सूचना। मनुचरित्र आरम्भं कुर्मः वा इति अपि सदाचारस्वरूपे नियमाः विषये सम्यक् अवगाहना भविष्यति तथैव इति अहं चिन्तयामि। अस्मिन् विषये वयम् अन्यान् अन्यान् पण्डितान् आहूय तत्रापि प्रश्नोत्तरपुरस्सरं यदि चिन्तनं कुर्मः, तत् परिसंवादः परिचर्चारूपेण यदि भविष्यति तर्हि यदा वयम् आरम्भं कुर्मः ते आगच्छन्ति। तर्हि अनेके अंशाः स्पष्टाः भवन्ति। वयं ग्रन्थे किमस्ति इति पठामः, चर्चां किमस्ति, विषये ये जनाः आगच्छन्ति, अग्रे किं कर्तव्यं सर्वमपि चिन्तनीयं। ग्रन्थे किमस्ति इति पठामः आरम्भे। अवश्यम् अवश्यम् अवश्यम्। तत्र स्थापितमपि अन्यश्लोकानि अपि स्थापितं खलु, तत्र निष्कासित्वा इति अत्र नास्ति। ओरिजिनल् मनुस्मृति एतत् श्लोकं नास्ति, तथैव वक्तुं शक्नुमः वा? ओरिजिनल् मनुचरित्रं मिलति वा? चिन्तनीयं तत्र अनेके विशेषाः सन्ति। अस्तु, अत्र वयं पश्यामः, कश्चन संक्षेपरामायणं पठामः इति वदति बध्रु भर्तृहरिविषये पठामः इति कस्यचन अभिप्रायः, योगवासिष्ठं पठामः इति कश्चन। अत्र चाट् माध्यमे स्थापितवन्तः। चाट् मध्ये पारायणं करोतु, पुनः पारायणं प्रयत्नं करोतु। योगवासिष्ठं भर्तृहरि उवाच संक्षेपरामायणं। संक्षेपरामायणं इति अधिकं रामायणे के धर्माणि विवरणं कृतवन्तः कति न आगच्छति। संक्षेपरामायणे कथा एव भविष्यति खलु।
हाँ नाम लघुवृत्तान्तः संक्षिप्तवृत्तान्तः भवति केवलं शतं अर्थात् श्लोकाः धर्मविषये अपि चर्चा अस्ति वा तत्र? अहं न पठितवान्। तत्र नास्ति, तत्र धर्माः न सन्ति। हाँ, धर्मविषये, राजनीतिज्ञविषये, जियोग्राफी विषये, गुणाः नीतिसूत्राणि विषये स्यात् भविष्यति। तत्र गुणाः सन्ति, धर्माः न सन्ति। गुणाः एव व्यक्तस्वरूपगुणाः एव अस्ति, परन्तु रामायण ओरिजिनल् गच्छति चेत् सत्यं राजनीति मन्त्री कर्तव्यं, मन्त्रिकर्तव्यं, राजकर्तव्यं सर्वे तथैव अवगाहनं कर्तुं शक्नुमः। सत्यं सत्यं सत्यं। संक्षिप्तरामायणम् अहं न चिन्तयामि। अस्तु भक्तसुभाषितं चिन्तनं कर्तुं शक्नुमः। योगवासिष्ठं बहु उद्गतग्रन्थं भविष्यति, उत्कृष्टग्रन्थं भविष्यति। तदापि अहं न चिन्तयामि। तदापि अहं न चिन्तयामि। पुनः प्रयत्नं करोतु। पुनः किं प्रयत्नं करोतु? महोदय तत्र कोऽपि पृष्टवान् अन्म्यूट् कर्तुं न शक्नोमि इति। अस्तु अस्तु अस्तु। सन्ध्यावनश्लोकान् अर्थं भवान् वृणोति चेत् उपयोगं भवति इति चिन्तनं कर्तुं शक्नुमः। महोदय, अहं काप्रेवर्यं प्रार्थयामि, निवेदयामि। भवतः सुमधुर संस्कृतभाषणं श्रोतुमेव वयं कक्षायां प्रतीक्षां प्रति वारं प्रति सप्ताहे प्रतीक्षां कुर्मः। विषयः किमपि भवेत्, निर्णयः विषये भवतः निर्णयः एव अस्माकं श्रेयसी भवति। तथैव तथैव भवति। अवश्यं सम्यक् सूचना अस्ति। भवानेव चिन्तयामः महोदय। तथैव तथैव चिन्तयामः। चिन्तयित्वा भवान् सामाजिकविषये सर्वेभ्यः अहं विषये पुनः दिनद्वयानन्तरं प्रभाकर महोदय, दिनद्वयानन्तरम् अहं भवता सह सम्भाषणं करोमि। अस्तु अस्तु अस्तु। तदा वयं सावकाशं चिन्तयामः। धन्यवादः। अस्तु, इदानीम् अहं तिष्ठामि, मम कार्यान्तरमस्ति। कृपया अस्तु, नमस्कारः। अङ्गीकुरु। धन्यवादः। कुमार महोदय, आम्, भवान् किञ्चित् संस्कृतभाषा सम्भाषणं कर्तुं शक्नोति वा? अहं करोमि। भवान् शिक्षणं करोति खलु महोदय? इतः पूर्वं वयं पठितवन्तः। बालकेन्द्रस्य विषये पञ्चमपाठः अभवत्, षष्ठमपाठमध्ये स्तः। अत्र षष्ठमपाठे शेर् करोमि। षष्ठमपाठे शेर् करोमि। शेर् स्क्रीन्। शेर् अस्तु, षष्ठमपाठः पठामः। वयं पूर्वं पुल्लिङ्गशब्दाः स्त्रीलिङ्गशब्दाः पठितवन्तः। स्थालिका स्त्रीलिङ्गशब्दः, पुल्लिङ्गशब्दाः। चषकः, चषकः, चषकौ, चषकाः। चषकः एकवचनमस्ति,
चषकौ द्विवचनमस्ति, चषकाः बहुवचनमस्ति। चषकः अस्ति, चषकौ स्तः, चषकाः सन्ति। दर्पणः अस्ति, दर्पणौ स्तः, दर्पणाः सन्ति। चमसः अस्ति, चमसौ स्तः, चमसाः सन्ति। सुधाखण्डः अस्ति, सुधाखण्डौ स्तः, सुधाखण्डाः सन्ति। दन्तकूर्चः अस्ति, दन्तकूर्चौ स्तः, दन्तकूर्चाः सन्ति। सूतः अस्ति, सूतौ स्तः, सूताः सन्ति। कोऽपि पुनः वक्तुं शक्नोति वा? कोऽपि जानन्ति आगच्छतु, वदतु। अन्यजनाः अपि न जानाति, ते अपि ज्ञातुं शक्नुमः। कोऽपि आगच्छतु अग्रे। सुरेश बाबू अग्रे आगच्छतु, पठतु। यदा वयम् उक्तवान् आं महोदय। चषकः चषकः एकवचनः, चषकाः चषकौ द्विवचनः, चषकाः बहुवचनः। चमसः एकवचनः, चमसौ द्विवचन, चमसाः बहुवचनः। दन्तकूर्चः एकवचनः, दन्तकूर्चौ एकवचनम्, एकं वचनम्। दन्तकूर्चः एकं वचनं, दन्तकूर्चौ द्विवचनं, दन्तकूर्चाः बहुवचनम्। एकवचनं सम्यक् एव। एकवचनं, द्विवचनं, बहुवचनं। दर्पणः इति एकवचनं, दर्पणौ इति द्विवचनं, दर्पणाः इति बहुवचनं। सुधाखण्डः इति एकवचनं, सुधाखण्डौ इति द्विवचनं, सुधाखण्डाः इति बहुवचनं। सूयतः इति एकवचनं, सूयतौ द्विवचनं, सूयताः बहुवचनं। अस्तु, वाक्यं वदतु इदानीं। चषकः अस्ति, एकं चषकं, चषकः अस्ति। चषकौ स्तः, चषकाः सन्तु। चमसः अस्ति, चमसौ स्तः, चमसाः सन्तु। दन्तकूर्चः अस्ति, दन्तकूर्चौ स्तः, दन्तकूर्चाः सन्ति। दर्पणः इति एकं दर्पणम् अस्ति, दर्पणौ दर्पणः अस्ति। द्वे दर्पणौ स्तः, दर्पणाः सन्ति। मोर् देन् 2। सुधाखण्डः अस्ति, सुधाखण्डौ स्तः, सुधाखण्डाः सन्ति। सूयतः अस्ति, सूयतौ स्तः, सूयताः सन्ति। मोर् देन् 2 bags. నా పేరు మీద పేరు రాశాను కదా, ఆ పేరు మీద పట్టరా. సుధాఖండः किमपि क्षम्यताम्। सुधाखण्डः अस्ति। अर्थं किं? सुधाखण्डं चाक् पीस्। दर्पणः मिरर्, चषकः ग्लास् एंड महोदय स्यूयतः नास्ति, स्यूतः। भवान् स्यूयतः इति उक्तवान्, स्यूतः। क्षम्यताम्। अस्तु महोदय।
एवं क्षम्यताम् उक्तवान् खलु हरि ओम् सुरेश बाबु गारु आं महोदय उक्तवान् खलु हाँ सो अकारान्त शब्दाः एते चषकः चषकौ चषकाः दर्पणः दर्पणौ दर्पणाः चमसः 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 चमसौ चमसाः सुधाखण्डः सुधाखण्डौ सुधाखण्डाः दन्तकूर्चः दन्तकूर्चौ दन्तकूर्चाः सूतः सूतौ सूताः तथैव एकवचन क्रिया अस्ति अस्ति द्विवचन क्रिया अस्ति स्तः बहुवचन क्रिया अस्ति सन्ति चषकः अस्ति चषकौ स्तः चषकाः सन्ति इति प्रयोगं दर्पणः अस्ति दर्पणौ स्तः दर्पणाः सन्ति चमसः अस्ति चमसौ स्तः चमसाः सन्ति सुधाखण्डः अस्ति सुधाखण्डः सुधाखण्डौ स्तः सुधाखण्डाः सन्ति दन्तकूर्चः अस्ति दन्तकूर्चौ स्तः दन्तकूर्चाः सन्ति सूतः अस्ति सूतौ स्तः सूताः सन्ति तथैव वाक्यप्रयोगम् अस्ति तथैव रामः अस्ति रामौ स्तः रामाः सन्ति महिला पुरुषः अस्ति पुरुषौ स्तः पुरुषाः सन्ति आचार्यः अस्ति आचार्यौ स्तः आचार्याः सन्ति प्रभाकरः अस्ति प्रभाकरौ स्तः प्रभाकराः सन्ति तथैव पाठः अस्ति पाठौ स्तः पाठाः सन्ति अस्तु तथैव किमपि अकारान्तशब्दं स्वीकृत्य राम तथैव शब्दं माधवः अस्ति माधवौ स्तः माधवाः सन्ति बालकः अस्ति बालकौ स्तः बालकाः सन्ति वृक्षः अस्ति वृक्षौ स्तः वृक्षाः सन्ति तथैव वाक्यरचना कर्तुं शक्नुमः किमपि पुल्लिङ्गशब्दं स्वीकृत्य एकवचनवाक्यं द्विवचनवाक्यं बहुवचनवाक्यं कर्तुं शक्नुमः अवगतमस्ति खलु तदनन्तरं स्त्रीलिङ्गशब्दाः स्वीकुर्मः स्थालिका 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 स्त्रीलिंग शब्द आ दीर्घम स्थालिका मापिका पेटिका मार्जनी ईकारं तत् अंकनी लेखनी तथैव सो अत्र प्रयोगं कथं कुर्मः स्थालिका स्थालिके स्थालिकाः मापिका मापिके मापिकाः पेटिका पेटिके पेटिकाः स्थालिका एकवचनं स्थालिके द्विवचनं स्थालिकाः बहुवचनं सो एका स्थालिका अस्ति एका स्थालिका अस्ति द्वे स्थालिके स्तः द्वे प्रथम यदा पठामः स्थालिका अस्ति स्थालिके स्तः स्थालिकाः सन्ति मापिका अस्ति मापिके स्तः मापिकाः सन्ति पेटिका अस्ति पेटिके स्तः पेटिकाः सन्ति तथैव प्रयोगं भविष्यति स्थालिका स्थालिके स्थालिकाः सो अस्ति स्तः सन्ति स्थालिका अस्ति स्थालिके स्तः स्थालिके द्वे स्थालिके स्थालिके स्तः स्थालिकाः सन्ति द्वे उपरि त्रीणि चत्वारि तिस्रः पञ्च चतुस्रः पञ्च षट् किमपि तथैव स्थालिकाः तो एका स्थालिका अस्ति एके द्वे स्थालिके स्तः बहवः स्थालिकाः सन्ति एका मापिका अस्ति द्वे मापिके स्तः
बहवः मापिकाः सन्ति। एका पेटिका अस्ति, द्वे पेटिके स्तः, बहवः पेटिकाः सन्ति। इदानीं मार्जनी, मार्जनी एकवचनं, मार्जन्यौ, मार्जन्यौ द्विवचनं, मार्जन्यः बहुवचनं, मार्जनी मार्जन्यौ मार्जन्यः, अंकनी अंकन्यौ अंकन्यः, लेखनी लेखन्यौ लेखन्यः, तथैव। सो अत्र कथं वदामः? मार्जनी अस्ति, मार्जन्यौ स्तः, मार्जन्यः सन्ति। अंकनी अस्ति, अंकन्यौ स्तः, अंकन्यः सन्ति। लेखनी अस्ति, लेखन्यौ स्तः, लेखन्यः सन्ति। इदानीम् अन्यं पदं स्वीकृत्य उपयोगं कुर्मः। स्थालिका, सीता, सीता अस्ति, सीते स्तः, सीताः सन्ति। लता अस्ति, लते स्तः, लताः सन्ति। रमा अस्ति, रमे स्तः, रमाः सन्ति। अस्तु, तथैव आकारं शब्दः। बाला अस्ति, बाले स्तः, बालाः सन्ति। पाठशाला अस्ति, पाठशाले स्तः, पाठशालाः सन्ति। अस्तु, तथैव क्रीडा अस्ति, क्रीडे स्तः, क्रीडाः सन्ति। पेटिका अस्ति, पेटिके स्तः, पेटिकाः सन्ति। उत्पेटिका अस्ति, उत्पेटिके स्तः, उत्पेटिकाः सन्ति। मार्जनी पार्वती एकमेव, एकशब्दः स्मृ। गौरी, गौरी गौर्यौ गौर्यः, गौरी अस्ति, गौर्यौ स्तः, गौर्याः गौर्यः सन्ति। पार्वती अस्ति, पार्वत्यौ स्तः, पार्वत्यः सन्ति। नदी अस्ति, नद्यौ स्तः, नद्यः सन्ति। तथैव उपयोगं कुर्मः, प्रयोगं कुर्मः। नेक्स्ट नपुंसकशब्दः। पुस्तकं, पुस्तकं, पुस्तक, पुस्तकं, पुस्तके, पुस्तकानि। मंदिरं, मंदिरे, मंदिराणि। कंदुकं, कंदिके, कंदिकानि। कृष्णफलकं, कृष्णफलके, कृष्णफलकानि। कंकतं, कंकते, कंकतानि। क्षीरं, क्षीरे, क्षीराणि। सो तदा एकवचनं, द्विवचनं, बहुवचनं। पुस्तकम् अस्ति, पुस्तके स्तः, पुस्तकानि सन्ति। कृष्णफलकम् अस्ति, कृष्णफलके स्तः, कृष्णफलकानि सन्ति। मंदिरम् अस्ति, मंदिरे स्तः, मंदिराणि सन्ति। कंकतम् अस्ति, कंकते स्तः, कंकतानि सन्ति। कंदुकम् अस्ति, कंदुके स्तः, कंदुकानि सन्ति। क्षीरम् अस्ति, क्षीरे स्तः, क्षीराणि सन्ति। तथैव एकवचनं द्विवचनं प्रयोगं कर्तुं शक्नुमः। इदानीं तथैव अभ्यासं कर्तुम् आवश्यकम्। इदानीं किञ्चित् प्रयोगं दत्तवन्तः। बालकः नाम अरुणः, बालकस्य नाम अरुणः। बालकः, एषः बालकः, एषः बालकः, खलु? एषः बालकः। बालकस्य नाम, बालकः, एषः बालकः, एषः बालकः। बालकस्य नाम अरुणः। एषः बालकः, बालकस्य नाम अरुणः। एषः पण्डितः, पण्डितस्य नाम माधवः। एषः देशभक्तः, देशभक्तस्य नाम भरतसिंहः। एषः ग्रामः, ग्रामस्य नाम लक्ष्मीपुरम्।
ఏషః నగరం ఏషః నాస్తి ఏతత్ నగరం నగరస్య నామ భాగ్యనగరం ఏతత్ నగరం నపుంసక శబ్దం ఏతత్ నగరం లేదా ఇదం నగరం ఏతత్ నగరం నగరస్య నామ భాగ్యనగరం तथा वक्तुं शक्नुमः अस्तु बालिका यदा स्त्रीलिङ्गशब्दमस्ति चेत् एषा बालिका एषा महिला एषा शिक्षिका एषा लेखनी एषा बालिका बालिकायाः इतः पूर्वं किं वर्तते बालकस्य पुल्लिङ्गशब्दं बालकस्य स्त्रीलिङ्गं बालिकायाः नाम गायत्री महिला एषा महिलायाः नाम सत्यवती एषा शिक्षिकायाः नाम मृदुला एषा लेखन्याः नाम पार्कर् श्रीलिङ्गशब्दस्य सम्भाषणम् इदानीं अत्र स्थापयामः आनन्दकुमार महोदय अत्र स्थापयामः पुनः आगामिवासरे पठामः आनन्दकुमार महोदय आनन्दकुमार महोदय हरि ओम ओम लक्ष्मी भगिनी अस्ति वा अस्तु ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 सत्यं वद धर्मं चर सर्वे जनाः सुखिनो भवन्तु गुरु ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः आगामी कक्षायां पुनः पठामः अत्र स्थापयामः जनगणमन कृत्वा कक्षां स्थापयामः अस्तु हरि ओम् जनगणमनाधिनायक जय हे भारत भाग्य विधाता पंजाब सिंधु गुजरात मराठा द्राविड उत्कल वंगा विंध्य हिमाचल यमुना गंगा उज्ज्वल जलधि तरंगा तव शुभ नामे जागे तव शुभाशिष माहे गाहे तव जय गाथा जनगण मंगलदायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे जय हिंद जय हिंद जय श्री राम जय श्री राम ధన్యవాదం గురువు अद्याहं किञ्चित् गुरुगुरु नमस्कारः अद्याहं किञ्चित् कार्ये अग्रः अस्मि तत्कारणात् त्वरितं समाप्तं कृतवान् क्षम्यताम् మీరు చెప్పిన పుస్తకం ఏం పుస్తకం అది ఎక్కడ ఉంది చెప్పగలరా ఏమన్నారు ఏమంటున్నారు ఎవరు మాట్లాడుతున్నారు ఆ పుస్తకం ఎక్కడన్నా దొరుకుతుందా అని అడుగుతున్నారు గురువు గారు మీరు చెప్పేది అది బాలకం నేను నా గ్రూప్ లో ఉన్నారు ఏ గ్రూప్ లో ఉన్నారు మీరు ఎవరు అడిగారు గురువు గారు ఎవరో అడిగారు అడిగిన వాళ్ళు నాకు మెసేజ్ పెట్టండి నేను పంపిస్తాను మీకు నా నెంబర్ ఇచ్చాను
చాట్లో నా నెంబర్ ఇచ్చాను 9246 ఎవరైనా పుస్తకం కావాలనుకుంటే నా గ్రూప్లో చేరండి. నాకు మెసేజ్ పంపిస్తే నేను గ్రూప్లో చేరుస్తాను, ఆ గ్రూప్లో పెడతాను. గ్రూప్లో లేని వాళ్ళు గ్రూప్లో ఉన్నవాళ్ళు ఏ గ్రూప్లో ఉన్నారో చెప్పండి. గ్రూప్లో లేని వాళ్ళు నాకు మెసేజ్ పెట్టండి ఏ గ్రూప్లో ఉన్నారు, ఆ గ్రూప్లో పెడతాను. అందరికీ ఇప్పటికి వస్తుంది. లేకపోతే నాకు డైరెక్ట్గా మెసేజ్ ఇవ్వండి, ఏదైనా గ్రూప్లో చేర్చి మీకు పంపిస్తాను. whoever wants these lessons నాకు మెసేజ్ పంపించండి. సమాపనం కుర్మః. బాబు, are you there? So let us close the class today. आगामी रविवासरे पुनः मिलामः. नमस्कार.